भासते तेषां महासमुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यवेशितचेतसां मय्येव मनः धत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अथ ऊर्ध्वं न संशय अथ चित्तं समाधातु न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामि सन्तु धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्मा परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथेतदप्यशक्तोऽसि कर्तुमद्योगमाश्रितः सर्वकर्मफलत्याग ततः कुरु यथात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानं विशिष्यते ज्ञानात् कर्मफलत्यागस्त्यागशान्तिरनन्तरम् अध्येष्टा सर्वभूतानां नेत्रः करुण एव च निर्ममो निरहङ्कार समदुःखसुखक्षमी सन्तुष्टः सततं योगी यथात्मा दृढनिश्चय मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः यस्मान्नोदिजते लोको लोकानोदिजते च यः हर्षामर्षभयोद्वेगैर्मुक्तो यः च स मे प्रियः अनपेक्षः सुधीर्दक्ष उदासीनो गतव्यतः सर्वारम्भकरित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभपरित्यागी यो मद्भक्तः स मे प्रियः ॐ तस्सदिति श्रीमद्भगवद्गीता सुपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोग नाम 12 अध्यायः।